श्रीनागशान्तिस्तोत्र आरक्तेन शरीरेण रक्तान्तायतलोचनः महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा शान्तिमाशु करोतु मे। शुश्वेतेन तु देहेन शुश्वेतोत्पलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकिर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापं विषं हत्वा शान्तिमाशु करोतु मे। अतिपीतेन देहेन विस्फुरद्भोगसम्पदा तेजसा चातिदीप्तेन कृतः स्वस्तिकलाञ्छनः नागरार्तक्षकः श्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविषावहः। अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कण्ठे रेखात्रयोपेतो घोरदष्ट्रायुधोत्यदः करकोटको महानागो विषदर्पबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे। पद्मवर्णेन देहेन चारुपदमातगीक्षणः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयम्। पुण्डरीकनिभेनापि देहेनामित तेजसा शङ्खशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनिर्धूत विषं घोरं शान्तिमाशु करोतु मे। श्यामेन देहभारेण श्रीमत्कमललोचनः विषदर्पबलोन्मत्तो ग्रीवायामेकरेखया शङ्खपालः श्रिया दीप्तः शिवपादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे। अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेशो नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम्। अन्तरिक्षे च ये नागाः स्वर्गसंस्थिताः गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिताः पाताले ये स्थिता नागाः सर्वेऽप्यन्ये समाहिताः रुद्रपादार्चने शान्ताः कुर्वन्तु मम शान्तिकम्। नागिन्यो नागपत्न्यश्च तथा कन्यः कुमारिकाः शिवभक्तः सुमनसः शान्तिं कुर्वन्तु मे सदा। यदिदं नागसंस्थानं कीर्तनाश्रवणादपि नं तं सर्पाविहिसन्ति न विषं क्रमते सदा। चिन्तितं सिद्ध्यते नित्यं तथा पापपरिक्षयः सिद्धिमाशु प्रयच्छन्ति सर्वविघ्नविवर्जिताः। श्रीनागराजकवचं नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः। अनन्तो मे शिरः पातु कंठम शंकर्षणस्तथा करकोटको नेत्रयुगमं कपिलः कर्णयुग्मकं वक्षः स्थलं नागयक्षः बाहु कालभुजंगमः
उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मरमाङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापदमः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायका। श्रीसर्पसूक्तम्। ब्रह्मलोकेषु ये सर्पाः शेषनागपरोगमाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। इन्द्रलोकेषु ये सर्पा वासुकी प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। कद्रवेयश्च ये सर्पाः मातृभक्तिपरायणाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। इन्द्रलोकेषु ये सर्पाः तक्षकः प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। सत्यलोकेषु ये सर्पा वासुकीना च रक्षिताः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। मलये चैव ये सर्पाः करकोटकप्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। पृथिव्यां चैव ये सर्पा ये साकेतवासिताः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। सर्वग्रामेषु ये सर्पा वसन्तीषु सञ्चिताः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। ग्रामे वा यदि वारण्ये ये सर्पः प्रचरन्ति च नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। समुद्रतीरे ये सर्पा जलवासिनः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। रसातलेषु ये सर्पा अनन्तादि महाबलाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। आरक्तेन शरीरेण रक्तान्तायतलोचनः महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा शान्तिमाशु करोतु मे। शुश्वेतेन तु देहेन शुश्वेतोत्पलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकिर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापं विषं हत्वा शान्तिमाशु करोतु मे। अतिपीतेन देहेन विस्फुरद्भोगसम्पदा तेजसा चातिदीप्तेन कृतः स्वस्तिकलाञ्छनः नागरार्तक्षकः श्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविषावहः। अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कंठे रेखात्रयोपेतो घोरदष्ट्रायुधोत्यदः करकोटको महानागो विषदर्पबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे। पद्मवर्णेन देहेन चारुपदमातगीक्षणः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो
हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयम् पुण्डरीकनिभेनापि देहेनामित तेजसा शङ्खशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनिर्धूत विषं घोरं शान्तिमाशु करोतु मे श्यामेन देहभारेण श्रीमत्कमललोचनः विषदर्पबलोन्मत्तो ग्रीवायामेकरेखया शङ्खपालः श्रिया दीप्तः शिवपादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेशो नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागाः स्वर्गसंस्थिताः गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिताः पाताले ये स्थिता नागाः सर्वेऽप्यन्ये समाहिताः रुद्रपादार्चने शान्ताः कुर्वन्तु मम शान्तिकम् नागिन्यो नागपत्न्यश्च तथा कन्यः कुमारिकाः शिवभक्तः सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनाश्रवणादपि नं तं सर्पाविहिसन्ति न विषं क्रमते सदा चिन्तितं सिद्ध्यते नित्यं तथा पापपरिक्षयः सिद्धिमाशु प्रयच्छन्ति सर्वविघ्नविवर्जिताः श्रीनागराजकवचं नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं शङ्कर्षणस्तथा करकोटको नेत्रयुगमं कपिलः कर्णयुग्मकं वक्षः स्थलं नागयक्षः बाहु कालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेय्यां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकः श्रीसर्पसूक्तम् ब्रह्मलोकेषु ये सर्पाः शेषनागपरोगमाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा इन्द्रलोकेषु ये सर्पा वासुकी प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा कद्रवेयश्च ये सर्पाः मातृभक्तिपरायणाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा इन्द्रलोकेषु ये सर्पाः तक्षकः प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा सत्यलोकेषु ये सर्पा वासुकीना च रक्षिताः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा मलये चैव ये सर्पाः करकोटकप्रमुखादयः
नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा पृथिव्यां चैव ये सर्पा ये साकेतवासिताः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा सर्वग्रामेषु ये सर्पा वसन्तीषु सञ्चिताः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा समुद्रतीरे ये सर्पा जलवासिनः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा रसातलेषु ये सर्पा अनन्तादि महाबलाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा आरक्तेन शरीरेण रक्तान्तायतलोचनः महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा शान्तिमाशु करोतु मे शुश्वेतेन तु देहेन शुश्वेतोत्पलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकिर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापं विषं हत्वा शान्तिमाशु करोतु मे अतिपीतेन देहेन विस्फुरद्भोगसम्पदा तेजसा चातिदीप्तेन कृतः स्वस्तिकलाञ्छनः नागरार्तक्षकः श्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविषावहः अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कंठे रेखात्रयोपेतो घोरदष्ट्रायुधोत्यदः करकोटको महानागो विषदर्पबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे पद्मवर्णेन देहेन चारुपदमातगीक्षणः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयम् पुण्डरीकनिभेनापि देहेनामित तेजसा शङ्खशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनिर्धूत विषं घोरं शान्तिमाशु करोतु मे श्यामेन देहभारेण श्रीमत्कमललोचनः विषदर्पबलोन्मत्तो ग्रीवायामेकरेखया शङ्खपालः श्रिया दीप्तः शिवपादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेशो नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागाः स्वर्गसंस्थिताः गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिताः पाताले ये स्थिता नागाः सर्वेऽप्यन्ये समाहिताः रुद्रपादार्चने शान्ताः कुर्वन्तु मम शान्तिकम् नागिन्यो नागपत्न्यश्च तथा कन्यः कुमारिकाः शिवभक्तः सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनाच्छ्रवणादपि नं तं सर्पा विहिसन्ति
न विषं क्रमते सदा चिन्तितं सिद्ध्यते नित्यं तथा पापपरीक्षयः सिद्धिमाशु प्रयच्छन्ति सर्वविघ्नविवर्जिताः। श्रीनागराज कवचं नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं शङ्कर्षणस्तथा करकोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षः स्थलं नागयक्षः बाहु कालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायका। श्रीसर्पसूक्तम् ब्रह्मलोकेषु ये सर्पाः शेषनागपरोगमाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा इन्द्रलोकेषु ये सर्पा वासुकी प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा कद्रवेयश्च ये सर्पाः मातृभक्तिपरायणाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा इन्द्रलोकेषु ये सर्पाः तक्षकः प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा सत्यलोकेषु ये सर्पा वासुकीना च रक्षिताः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा मलये चैव ये सर्पाः करकोटकप्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा पृथिव्यां चैव ये सर्पा ये साकेतवासिताः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा सर्वग्रामेषु ये सर्पा वसन्तीषु सञ्चिताः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा ग्रामे वा यदि वारण्ये ये सर्पः प्रचरन्ति च नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा समुद्रतीरे ये सर्पा जलवासिनः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा रसातलेषु ये सर्पा अनन्तादि महाबलाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा आरक्तेन शरीरेण रक्तान्तायतलोचनः महाभोगकृताटोपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा शान्तिमाशु करोतु मे शुश्वेतेन तु देहेन शुश्वेतोत्पलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकिर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापं विषं हत्वा
शान्तिमाशु करोतु मे। अतिपीतेन देहेन विस्फुरद भोगसम्पदा तेजसा चातिदीप्तेन कृतः स्वस्तिकलाञ्छनः। नागरार्तक्षकः श्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविशावहः। अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कण्ठे रेखात्रयोपेतो घोरदष्ट्रायुधोत्यदः। करकोटको महानागो विषदर्पबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे। पद्मवर्णेन देहेन चारुपदमातगीक्षणः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः। ख्यातः पद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयम्। पुण्डरीकनिभेनापि देहेनामित तेजसा शङ्खशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा। महापद्मो महानागो नित्यं पशुपतौ रतः विनिर्धूत विषं घोरं शान्तिमाशु करोतु मे। श्यामेन देहभारेण श्रीमतकमललोचनः विषदर्पबलोन्मत्तो ग्रीवायामेकरेखया। शङ्खपालः श्रिया दीप्तः शिवपादाब्जपूजकः महाविषं महापापं हत्वा शान्तिं करोतु मे। अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः। कुलिको नागराजेशो नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम्। अन्तरिक्षे च ये नागाः स्वर्गसंस्थिताः गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिताः पाताले ये स्थिता नागाः सर्वेऽप्यन्ये समाहिताः रुद्रपादार्चने शान्ताः कुर्वन्तु मम शान्तिकम्। नागिन्यो नागपत्न्यश्च तथा कन्यः कुमारिकाः शिवभक्तः सुमनसः शान्तिं कुर्वन्तु मे सदा। यदिदं नागसंस्थानं कीर्तनाच्छ्रवणादपि नं तं सरपाविहिसन्ति न विषं क्रमते सदा। चिन्तितं सिद्ध्यते नित्यं तथा पापपरिक्षयः सिद्धिमाशु प्रयच्छन्ति सर्वविघ्नविवर्जिताः। श्रीनागराजकवचं नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः। ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणिविराजितः। सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः। अनन्तो मे शिरः पातु कण्ठं शङ्कर्षणस्तथा करकोटको नेत्रयुगमं कपिलः कर्णयुग्मकं वक्षः स्थलं नागयक्षः बाहो कालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मरमाङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः। श्रीसर्पसूक्तम् ब्रह्मलोकेषु ये सर्पाः
शेषनागपरोगमाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा इन्द्रलोकेषु ये सर्पा वासुकी प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा कद्रवेयश्च ये सर्पाः मातृभक्तिपरायणाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा इन्द्रलोकेषु ये सर्पाः तक्षकः प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा सत्यलोकेषु ये सर्पाः वासुकीना च रक्षिताः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा मलये चैव ये सर्पाः करकोटकप्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा पृथिव्यां चैव ये सर्पाः ये साकेतवासिताः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा सर्वग्रामेषु ये सर्पाः वसन्तीषु सञ्चिताः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा ग्रामे वा यदि वारण्ये ये सर्पः प्रचरन्ति च नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा समुद्रतीरे ये सर्पा जलवासिनः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा रसातलेषु ये सर्पा अनन्तादि महाबलाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा।